गतसप्ताहे अस्माभिः अन्ते अत्र समापितमासीत्। रूपिणी तु तदा राजन् दर्शयामास तं नृपम् अग्निहोत्रात् समुत्थाय हर्षेण महतान्विता उवाच चैनं वरदा वचनं पार्थिवं तदा सातमश्वपतिं राजन् सावित्री नियमे स्थितम् इति आवरणे अस्ति। तावत्पर्यन्तम् अस्माभिः पठितम्। इदानीं सा तत् प्रत्यक्षा भूत्वा तं पृच्छति। सावित्री उवाच। सावित्री अत्र इदानीं वदति ब्रह्मचर्येण शुद्धेन दमेन नियमेन च सर्वात्मना च भक्त्या च तुष्टास्मि तव पार्थिव। शुद्धेन ब्रह्मचर्येण दमेन नियमेन च भक्त्या च सर्वात्मना तुष्टास्मि हे पार्थिव इति संबोध्य सा वदति हे पार्थिव तव ब्रह्मचर्येण कीदृशेन शुद्धेन ब्रह्मचर्येण तन्नाम सः ब्रह्मचर्यं पालयन् तपः आचरितवान् अतः तेन शुद्धेन ब्रह्मचर्येण दमेन दमः इत्युक्ते इन्द्रियनिग्रहः इत्यर्थः शमः इत्यस्य मनोनिग्रहः इति दमः इत्यस्य इन्द्रियनिग्रहः इत्यर्थः तथैव नियमेन नियमः इत्युक्ते अत्र व्रतम् इति तत्र व्रतस्य अङ्गभूतानि यानि यानि तत्र आचरणानि सन्ति तानि सर्वाण्यपि अत्र नियमः इत्यनेन स्वीकरणीयानि एवञ्च नियमेन इत्युक्ते भवता इदानीम् आचरितेन व्रतेन भक्त्या च यां भक्तिं भवान् दर्शितवान् तया भक्त्या च सर्वात्मना तुष्टास्मि सर्वात्मना इत्युक्ते सर्वैरपि प्रकारैः अहं तुष्टा अस्मि इति तम् उद्दिश्य तं सम्बोध्य वदति। पार्थिवः इत्यस्य राजा इत्यर्थः। तदा एकक्षणम् अग्रिमपुटं वरं वृणीष्वाश्वपते मद्रराजय दीप्सितं न प्रमादस्य धर्मेषु कर्तव्यस्ते कथञ्चन। पुनः पुनः वदति हे अश्वपते अश्वपते इति पुनः तस्य राज्ञः सम्बोधनं वरं वृणीष्व पुनः मद्रराज इत्यपि तस्य सम्बोधनमेव यतोहि सः मद्रदेशस्य राजा अश्वपतिः इति तस्य नाम अतः तत्र मद्रराज इत्यपि सम्बोधयति अश्वपते इत्यपि सम्बोधयति। हे मद्रराज अश्वपते यदीप्सितं तं वरं वृणीष्व इत्युक्ते भवान् यं वरम् इच्छति तं वरं वृणीष्व। वृणीष्व इति अत्र वस्तुतः मध्यमपुरुषे अस्ति त्वं वृणीष्व इति। वृणीते इति क्रियापदं वृणीते वृणाते वृणते इति तत्र रूपाणि भवन्ति। लोट्लकारे मध्यमपुरुषे एकवचनरूपं भवति वृणीष्व इति। न प्रमादश्च धर्मेषु कर्तव्यस्ते कथञ्चन। किन्तु यदा भवान् वरं पृच्छति तदा धर्मविषये भवता प्रमादः न करणीयः। प्रमादः इत्युक्ते दोषः इत्युक्ते धर्मलोपः न करणीयः। धर्मसम्मतं यं कमपि वरं भवान् प्रष्टुं शक्नोति। कथञ्चन धर्मेषु प्रमादः त्वया न कर्तव्यः। कथञ्चन इत्युक्ते केनापि प्रकारेण धर्मविषये भवता प्रमादः न कर्तव्यः। इत्युक्ते धर्मसम्मतं वरं यं कमपि भवान् पृच्छतु इति सावित्री वदति। सावित्रीदेवी वदति। तदा अश्वपतिः वरं पृच्छति। अश्वपतिरुवाच अपत्यार्थः समारम्भः कृतो धर्मेप्सया मया पुत्रा मे बहवो देवि भवेयुः कुलभावनाः।
मया अपत्यार्थः समारम्भः कृतः। इदानीं यः समारम्भः मया कृतः, समारम्भः इत्युक्ते एतस्य व्रतस्य आरम्भः, एतस्य व्रतस्य आचरणं, स एव समारम्भः अत्र। किमर्थं कृतः? अपत्यार्थः, अपत्यानि उद्दिश्य, इत्युक्ते अपत्यानि अपेक्षितानि इति चिन्तयित्वा अथवा अपत्यानाम् अपेक्षां कृत्वा अपत्यानाम् अपेक्षां कृत्वा मया एषः समारम्भः कृतः, एषः नियमः आचरितः, एतद् व्रतम् आचरितम्। किमर्थम् अपत्यानि अपेक्षितानि? पुनः धर्मेप्सया, धर्मस्य ईप्सा मम अस्ति इति कारणेन अहं व्रतम् आचरितवान्। ईप्सा इत्युक्ते आप्तुम् इच्छा, ईप्सा इत्युक्ते प्राप्तुम् इच्छा इत्यर्थः। इत्युक्ते अत्र धर्मः इति शब्दस्य पुण्यम् इत्यर्थः। यतोहि धर्मः इति शब्दस्य अनेके अर्थाः सन्ति। कर्तव्यम् इति एकः अर्थः, तथैव पुण्यम् इति अपरः अर्थः भवति। कर्तव्यम् इत्यस्मिन् अर्थे धर्मः इति शब्दः प्रयुज्यते चेत् तर्हि धर्मः कर्तव्यः, धर्मः आचरणीयः इत्येवं प्रयोगः। किन्तु अत्र धर्मस्य ईप्सा इति अस्ति, इत्युक्ते धर्मं प्राप्तुम् इच्छा इत्यर्थः। तर्हि अत्र धर्मः इति शब्दस्य पुण्यम् इत्येव अर्थः भवेत्। तर्हि धर्मेप्सया इत्युक्ते पुण्यं प्राप्तुम् इच्छया, आप्तुम् इच्छा ईप्सा इति सन्नन्तं रूपं तत्। धर्मं प्राप्तुम् पुण्यं प्राप्तुम् इच्छया मया अपत्यानि उद्दिश्य एषः नियमः पालितः, एतद् व्रतं पालितम्। पुत्रा मे बहवो देवि भवेयुः कुलभावनाः। मम कुलस्य भावनाः इत्युक्ते ये मम कुलं भावयन्ति, भावयति इत्युक्ते आराधयति, पूजयति इति एकः अर्थः। अत्र भावनः इत्युक्ते यः भावयति सः भावनः इत्युक्ते यः प्रवर्तयति, यः अनुवर्तयति, यः उत्पादयति सः इत्यर्थः। भवति इत्युक्ते अस्ति इति, भावयति इत्युक्ते किं? यः यथा भवेत् तथा करोति इत्यर्थः। भावयति इत्युक्ते तन्नाम उत्पादयति अथवा प्रवर्तयति, अनुवर्तयति, वर्धयति इत्येवम् अर्थाः भवन्ति। एवञ्च मम कुलस्य अनुवर्तनं ये कुर्वन्ति तादृशाः बहवः पुत्राः मम भवेयुः। एकः पुत्रः इति न, बहवः पुत्राः अपेक्षिताः इति सः वरं पृच्छति। अपत्यार्थः समारम्भः कृतो धर्मेप्सया मया, पुत्रा मे बहवो देवि भवेयुः कुलभावनाः। तुष्टास्मि यदि मे देवि वरमेतं वृणोम्यहम्, सन्तानं परमो धर्म इत्याहुर्मां द्विजातयः। किमर्थमहम् एतमेव वरं पृच्छामि इति चेत्, सन्तानं परमः धर्मः इति द्विजातयः माम् आहुः। द्विजातयः इत्युक्ते द्विजाः, विप्राः। ते मां किम् आहुः, ते मां किम् उक्तवन्तः इति चेत्, सन्तानम् एव परमः धर्मः। गृहस्थस्य, तत्रापि विशिष्य राज्ञः परमः धर्मः कः इत्युक्ते सन्तानम्। सन्तानप्राप्तिरेव तस्य परमः धर्मः। किमर्थम् इति चेत्, तस्य राज्यस्य उत्तराधिकारिरूपेण उत्तमः कश्चित् राजा अग्रे अपेक्षितः। तदर्थम् उत्तमं सन्तानं सर्वे राजानः इच्छन्ति। सः एव राज्ञां धर्मः इति कारणेन सन्तानमहं प्राप्तुम् इच्छामि। अतः यदि मे तुष्टासि हे देवी, एतं वरम् अहं वृणोमि, वरमेतं वृणोम्यहम्, एतं वरम् अहं वृणोमि। यदि मम तपसा, मम व्रतेन भवती यदि तुष्टा अस्ति, सन्तुष्टा अस्ति,
त्वं यदि सन्तुष्टा असि तर्हि एतं वरम् इदानीं मया यदुक्तं सन्तानं पुत्राः अपेक्षिताः इति तं वरम् अहं वृणोमि। अत्र पूर्वस्मिन् श्लोके वृणीष्व इत्यत्र वृणीते इति तत्र आत्मनेपदिप्रयोगः कृतः। अत्र वृणोमि इति परस्मैपदिप्रयोगः, किन्तु अत्र क्रियापदं भिन्नमस्ति। वृणीष्व इत्यत्र वृणीते इति क्रियापदं, तस्यैव परस्मैपदिरूपं न वृणोमि इति। यतोहि वृणोति इत्यस्य वृणोति इति क्रियापदमपि उभयपदी एव। वृणोति इति परस्मैपदिरूपं, वृणुते इति आत्मनेपदिरूपं। वृणुते, वृण्वाते, वृण्वते इति आत्मनेपदिरूपाणि भवन्ति। किन्तु वृणीष्व इत्यत्र यद्रूपं वयं पश्यामः तत् वृणुते इत्यस्य लोट्लकाररूपं न, अपि तु वृणीते इत्यस्य लोट्लकाररूपं। वृणुते इत्यस्य लोट्लकाररूपं चेत् वृणुष्व इति भवेत्, वृणुष्व इति। किन्तु अत्र वृणीष्व इत्यस्ति, अतः वृणीते इत्यस्य रूपं तत्। अतः अत्र धातुः एव भिन्नः अस्ति। वृञ् इति धातुः, तत्र धातुस्वरूपे किञ्चित् भेदः अस्ति, तत्र द्रष्टव्यम् उभयत्रापि। एवञ्च अहम् एतं वरं वृणोमि, इच्छामि इति सः वदति। तदा अग्रे सावित्री वदति, सावित्री उवाच पूर्वमेव मया राजन् अभिप्रायमिमं तव ज्ञात्वा पुत्रार्थमुक्तो वै भगवान्स्ते पितामहः। हे राजन्, तव इमम् अभिप्रायं पूर्वमेव ज्ञात्वा मया ते पितामहः भगवान् पुत्रार्थं मया उक्तः इत्येवं तत्र अन्वयः। तव इमम् अभिप्रायं पूर्वमेव ज्ञात्वा इत्युक्ते भवतः अभिप्रायम् अहं पूर्वमेव ज्ञातवती आसम्। तथा ज्ञात्वा भवते पुत्रम् अनुग्रहीतुम् अहं पितामहं तन्नाम ब्रह्माणं पूर्वमेव उक्तवती अस्मि। ते भगवान् पितामहः तन्नाम ब्रह्मा मया पुत्रार्थम् उक्तः, तव पुत्रार्थं मया उक्तः इत्युक्ते मया तत्र निवेदनं कृतम् इति वदति। प्रसादाच्चैव तस्मात् ते स्वयंभू विहिताद् भुवि कन्या तेजस्विनी सौम्या क्षिप्रमेव भविष्यति। प्रसादाच्चैव तस्मात्, तस्मात् प्रसादात् इत्युक्ते ब्रह्मणः प्रसादात् स्वयंभू विहितात्, भुवि स्वयंभू विहितात् कन्या तेजस्विनी सौम्य क्षिप्रमेव भविष्यति। अत्र स्वयंभू इति शब्दस्य ब्रह्मा इत्यर्थः। अत्र ऊकारान्त पुंलिङ्गशब्दः एषः। अत्र किञ्चित् शब्दविषये वक्तव्यं चेत् स्वयंभू इति ऊकारान्त पुंलिङ्गशब्दः तेन स्वयंभुवा विहितं स्वयंभू विहितम् इति वस्तुतः तत्र पाणिनीयप्रयोगः स्वयंभू विहितः इति भवति। किन्तु अत्र स्वयंभू विहितः इति आर्षप्रयोगः अस्ति। अत्र महाभारते रामायणे च अस्माभिः एतदपि एकं स्मर्तव्यं यत् केचन प्रयोगाः अत्र अस्माभिः कर्तुं न शक्याः, अस्माभिः ते प्रयोगाः न करणीयाः। किमर्थम् इत्युक्ते ते अपाणिनीयाः भवन्ति। अपाणिनीयाः इत्युक्ते पाणिनेः व्याकरणपरिष्कारः यः अस्ति
अथवा पाणिनिना कृताः ये व्याकरणनियमाः सन्ति तैः नियमैः न बद्धाः, तेभ्यः नियमेभ्यः बहिर्भूताः एते प्रयोगाः सन्ति। इत्युक्ते तेषां नियमानाम् अत्र पालनं न कृतं। कारणं किम्? अत्र व्यासः पाणिनेः अपेक्षया अतीव प्राचीनः, वाल्मीकिस्तु इतोपि प्राचीनः, व्यासः एव वाल्मीकेरपेक्षया अत्यन्तं प्राचीनः। तेन कारणेन व्यासस्य काले पाणिनेः व्याकरणं किमपि नासीत्। तस्य काले यादृशं संस्कृतं प्रचलति स्म, तस्मिन् काले प्रचलितं संस्कृतं यदासीत् तेन संस्कृतेन महाभारतं रचितम्, अथवा वाल्मीकेः काले यत् संस्कृतं प्रचलितमासीत् तेन संस्कृतेन महाभारतं रचितम्। अतः तत्र पाणिनिपूर्वप्रयोगाः इत्युक्ते पाणिनेः व्याकरणपरिष्कारः यदा नासीत् तदानीं यः प्रयोगः तत्र प्रचलति स्म तादृशाः बहवः प्रयोगाः दृश्यन्ते। तानेव वयम् आर्षप्रयोगाः इति वदामः। आर्षप्रयोगः इत्युक्ते ऋषीणां प्रयोगः इति, ऋषिभिः कृताः प्रयोगाः। अत्र इदानीं स्वयंभू इति ऊकारान्तशब्दः चेत् स्वयंभूविहितात् इत्यत्र समासेऽपि ऊकारः भवति, किन्तु अत्र स्वयंभूविहितादिति ह्रस्वः अस्ति, आर्षप्रयोगः इति अस्माभिः स्वीकरणीयम्। इत्युक्ते अस्माभिः प्रयोगः करणीयः चेत् स्वयंभूविहितादिति ऊकारसहितः एव प्रयोगः अत्र करणीयः। इत्युक्ते वयं यदा स्वकीयं वाक्यं रचयामः तदा तत्र ऊकारः दीर्घः एव भवेत्, अत्र आर्षप्रयोगः। एवञ्च भुवि इत्युक्ते भूमौ ब्रह्मणा यः प्रसादः विहितः, प्रसादः इत्युक्ते अत्र अनुग्रहः, यः प्रसादः विहितः तेन, विहितः इत्युक्ते कृतः इति, यः अनुग्रहः तेन कृतः स्वयंभुवा, तत्र स्वयंभू इत्यस्य तृतीयायां स्वयंभुवा इति भवति। एवं तेन भुवि इत्युक्ते भूमौ कन्या तेजस्विनी सौम्य क्षिप्रमेव भविष्यति, तेजस्विनी काचित् कन्या क्षिप्रमेव भविष्यति। तेजस्विनी इत्युक्ते यस्याः महत् तेजः अस्ति तादृशी काचित् कन्या भविष्यति। उत्तरञ्च न ते किञ्चित् व्याहर्तव्यं कथञ्चन, पितामह निसर्गेण तुष्टा ह्येतत् ब्रवीमि ते। उत्तरञ्च न ते किञ्चित् व्याहर्तव्यं कथञ्चन, अस्मिन् विषये भवता किमपि प्रत्युत्तरं न दातव्यम्। न किञ्चित् उत्तरम्, उत्तरम् इत्युक्ते तत्र आङ्ग्लभाषायाम् आर्ग्युमेण्ट् इति वदन्ति खलु, तत् भवता न करणीयम् इति। इत्युक्ते एवं न, मम अन्यदेव अपेक्षितं, मम पुत्रः एव अपेक्षितः इति एवं रीत्या भवता तत्र आक्षेपः न करणीयः। उत्तरं किञ्चित् न व्याहर्तव्यम्, व्याहर्तव्यम् इत्युक्ते वक्तव्यं, न व्याहर्तव्यम् इत्युक्ते अत्र उत्तरं न वक्तव्यम् इत्यर्थः। व्याहरति इति क्रियापदं, वदति इत्यर्थः, अतः व्याहर्तव्यम् इत्युक्ते वक्तव्यं। भवता केनापि प्रकारेण, कथञ्चन केनापि प्रकारेण न किमपि उत्तरं वक्तव्यम्। किमर्थं? पितामह निसर्गेण तुष्टा ह्येतत् ब्रवीमि ते। ब्रह्मणः आज्ञा एवमस्ति, पितामहस्य निसर्गः, अत्र निसर्गः इति शब्दस्य आज्ञा इत्यर्थे प्रयोगः कृतः। एवञ्च पितामहस्य ब्रह्मणः यः निसर्गः, या आज्ञा अस्ति तया आज्ञया तुष्टा भूत्वा अहं भवन्तम् एतत् ब्रवीमि, एतत् वदामि। ब्रवीति इत्युक्ते वदति इत्यर्थः। मार्कण्डेय उवाच, इदानीं वस्तुतः एतां कथां मार्कण्डेयः युधिष्ठिरम् उद्दिश्य वदति, इत्युक्ते तदस्माभिः न विस्मर्तव्यम्। अत्र सत्यवान् सत्यवतः सावित्र्याः च कथां मार्कण्डेयः युधिष्ठिरम् उद्दिश्य वदन् अस्ति। एतावदुक्त्वा इदानीं मार्कण्डेयः वदति,
सतथेति प्रतिज्ञाय सावित्र्या वचनं नृपः प्रसादयामास पुनः क्षिप्रमेतद्भविष्यति। सः तथा इति प्रतिज्ञाय, सः इत्युक्ते सः अश्वपतिः राजा, तथा तथा इत्युक्ते अस्तु तथा एव भवतु इति। अत्र तथा इति अङ्गीकारः, तेन अङ्गीकारः दर्शितः। अस्तु यथा भवत्या उक्तं तथैव भवतु, यथा ब्रह्मणः इच्छा अस्ति तथैव भवतु। सः तथा इति प्रतिज्ञाय, प्रतिज्ञाय इत्युक्ते अत्र तथा इति अङ्गीकृत्य इत्यर्थः। प्रतिज्ञाय इत्युक्ते अत्र अङ्गीकृत्य। सावित्र्या वचनं नृपः, सावित्र्याः तद्वचनं सः अस्तु इति अङ्गीकृत्य प्रसादयामास पुनः क्षिप्रमेतद् भविष्यति। तत्र प्रसादयामास इति शब्दः वस्तुतः निजन्तप्रयोगः अस्ति। इत्युक्ते सः सन्तोषितवान् इत्युक्ते अन्यस्य सन्तोषं जनितवान्, अन्यस्य प्रसादं जनितवान् इति अर्थः भवति प्रसादयामास इति। तत्र प्रसीदति इति क्रियापदं, मूलं क्रियापदम् इत्युक्ते अत्र प्रा इति उपसर्गः अस्ति, केवलं सीदति इति भवति। सीदति इत्यस्य नश्यति इत्यर्थः, किन्तु प्रसीदति इति क्रियापदं प्रा इति उपसर्गः यदा योज्यते तदा प्रसीदति इति भवति, तस्य सन्तुष्टः भवति इत्यर्थः। तस्य निजन्तरूपमस्ति प्रसादयति इति। तर्हि प्रसादयति इत्यस्य अर्थः भवति सन्तोषं कारयति, अन्येषां सन्तोषम् उत्पादयति, अन्येषां सन्तोषं जनयति इत्यर्थः। अत्र सः सावित्रीं प्रसादयामास इति तात्पर्यं भवति। क्षिप्रमेतद् भविष्यति, अस्तु एतत् तर्हि क्षिप्रं भविष्यति इति सः स्वयं सन्तोषम् अपि प्राप्तवान्, सावित्रीमपि सन्तोषितवान्। किमर्थं सावित्र्याः किमर्थं सन्तोषः भवति इति चेत् सः किमपि प्रत्युत्तरं न दत्तवान् इति कारणेन स्यात्। अत्र कारणं किमिति नोक्तम्। आहत्य क्षिप्रमेव कन्यायाः जन्म भविष्यति इत्येवं सः स्वयं सन्तुष्टः, अन्यानपि सन्तोषितवान्। अन्तर्हितायां सावित्र्यां जगाम स्वपुरं नृपः स्वराज्ये चावसद्वीरः प्रजाधर्मेण पालयन्। इदानीं सः अन्तर्हितायां सावित्र्यां स्वपुरं जगाम, सः नृपः, सः राजा सावित्र्याम् अन्तर्हितायां सत्यां स्वपुरं जगाम, सति सप्तमी अत्र। सावित्र्याम् अन्तर्हितायां सत्यां, यदा सावित्री अन्तर्हिता सञ्जाता तदा सः स्वपुरं जगाम, स्वस्य नगरं, पुरम् इत्युक्ते स्वनगरं जगाम। अन्तर्हिता इत्यस्य अदृश्या जाता इत्यर्थः। यदा सावित्री अदृश्या जाता तदा इत्यर्थः। अन्तर्हितः, अन्तर्हिता, अन्तर्धानम् इति तत्र अन्तर्धानक्रिया, अन्तर्दधाति अथवा अन्तर्धत्ते इति क्रियापदं तत्र। इत्युक्ते अदृश्यः भवति इति। तर्हि यदा सावित्री अन्तर्हिता तदा इत्युक्ते सावित्र्याः अन्तर्धानानन्तरं वरं दत्त्वा सा अन्तर्हिता, ततः परं सः स्वपुरं जगाम, स्वराज्यं सः जगाम। स्वराज्ये चावसद्वीरः प्रजाः धर्मेण पालयन्, तत्र प्रजाः इति विसर्गः अस्ति वस्तुतः, किन्तु तस्य लोपः जातः। धर्मेण इति अग्रे अस्ति खलु, तेन कारणेन तत्र प्रजाः इत्यत्र विद्यमानस्य विसर्गस्य लोपः जातः। तत् स्वीयाः प्रजाः धर्मेण पालयन्, धर्ममार्गेण प्रजानां पालनं कुर्वन् सः स्वराज्ये, सः वीरः स्वराज्ये च अवसत्, स्वीये राज्ये तन्नाम मद्रराज्ये सः वासं कृतवान्।
कस्मिंश्चित्तु गते काले स राजा नियतौ व्रतः ज्येष्ठायां धर्मचारिण्यां महिष्यां गर्भमादधे। कस्मिंश्चित् तु गते काले स राजा नियतौ व्रतः। कस्मिंश्चित् काले गते इत्युक्ते कश्चन कालः अतीतः। सः राजा नियतौ व्रतः। नियतव्रतः इत्युक्ते नियतं व्रतं यस्य सः नियतौ व्रतः इत्युक्ते नियतरूपेण यः व्रतं पालयन् भवति सः नियतौ व्रतः इति। नियतरूपेण रेग्युलर्ली यः नियमं व्रतं पालयति सः तादृशः नियतौ व्रतः सः राजा। ज्येष्ठायां धर्मचारिण्यां महिष्यां गर्भमादधे। ज्येष्ठायां धर्मचारिण्यां महिष्याम्। अत्र महिषी इति शब्दस्य राज्ञः प्रमुखपत्नी इत्यर्थः। इत्युक्ते प्रमुखपत्नी इत्युक्ते तत्र राज्ञः पत्न्यः बह्व्यः स्युः, किन्तु तत्र ज्येष्ठा या भवति सा एव पट्टमहिषी इत्यपि उच्यते। महिषी तत्र सा एव उच्यते। तस्यां धर्मचारिण्यां धर्मं चरति सा, धर्माचरणे सर्वदा युक्ता, तादृश्यां धर्मचारिण्यां ज्येष्ठायां महिष्याम् इत्युक्ते राज्ञः पत्नीषु ज्येष्ठा या अस्ति तस्यां गर्भम् आदधे, गर्भं स्थापितवान्। आदधे इत्युक्ते तत्र स्थापितवान् इति। आधत्ते इत्युक्ते स्थापयति इत्युक्ते इदानीं सा गर्भधारणां कृतवती देवी। राजपुत्र्यास्तु गर्भस्थ मालव्या भरतर्षभा व्यवर्धत तदा शुक्ले तारापतिरिवाम्बरे। सः राजपुत्र्याः गर्भः तु तस्याः राजपुत्र्याः मालव्याः। अत्र मालवी इति तस्य नाम न, अपि तु तस्याः प्रदेशनाम्ना तस्याः अभिज्ञानं। तत्र मालवः इति कश्चन प्रान्तः इदानीं मध्यप्रदेशः यः अस्ति तत्र भवति। तत्र भोपाल् इत्यादि अस्ति खलु, तत्र समीपे विद्यमानः प्रान्तः, समीपे विद्यमानः प्रदेशः मालवः इति। तस्मात् मालवप्रान्तात् आनीता आसीत् सा इत्युक्ते तस्याः जन्मस्थानं मालवप्रान्तः आसीत्। तेन कारणेन तस्याः मालवी इति नाम। वस्तुतः तस्य नाम इति वक्तुं न शक्यते, तस्याः नाम यत्किमपि स्यात्, किन्तु अत्र प्रदेशनाम्ना तस्याः तत्र व्यपदेशः अथवा तस्याः सम्बोधनं क्रियते अत्र। एवञ्च मालव्याः तस्याः राजपुत्र्याः सः गर्भः व्यवर्धत। हे भरतर्षभ, भरतर्षभ इत्युक्ते भरतश्रेष्ठ इत्यर्थः। राजर्षभः भरतर्षभः इत्येवं रीत्या तत्र ऋषभः इति शब्दस्य प्रयोगः क्रियते। ऋषभः इति शब्दस्य वस्तुतः वृषभः इति अर्थः, किन्तु अत्र ऋषभः इति शब्दस्य श्रेष्ठः इति अर्थः अस्ति। हे भरतर्षभ, भरतकुलस्य श्रेष्ठ, तस्याः गर्भः मालव्याः राजपुत्र्याः मालव्याः सः गर्भः व्यवर्धत, वृद्धिं प्राप्नोत् इत्युक्ते तस्याः गर्भस्य वृद्धिः जाता। कथमिव? शुक्ले तारापतिरिवाम्बरे। शुक्लपक्षे अम्बरे, अम्बरे इत्युक्ते आकाशे, तारापतिः इव, तारापतिः इत्युक्ते चन्द्रः, ताराणां पतिः नक्षत्राणां पतिः इत्युक्ते चन्द्रः। आकाशे चन्द्रस्य वृद्धिः शुक्लपक्षे यथा भवति प्रतिदिनं तत्र वृद्धिः भवति। प्रतिपत्तः आरभ्य पूर्णिमापर्यन्तं प्रतिदिनं तत्र वृद्धिः भवति। एवं रीत्या एतस्याः गर्भस्यापि दिने दिने वृद्धिः अजायत, वृद्धिः सञ्जाता इत्यर्थः। शुक्ले इत्युक्ते शुक्लपक्षे इत्यर्थः, शुक्लवर्णः इति न, शुक्लपक्षः इति। प्राप्ते काले तु सुषुवे कन्यां राजीवलोचनाम्।
प्राप्ते काले इत्युक्ते नवसु मासेषु पूर्णेषु सत्सु यदा 9 मासाः पूर्णाः जाताः प्राप्ते काले सा राजीवलोचनां कन्यां सुषुवे। काञ्चित् कन्याम् इत्युक्ते स्त्री अपत्यं तत्र सञ्जातं, काचित् कन्या सञ्जाता तयोः। कीदृशी कन्या? राजीवलोचना कन्या। राजीवम् इत्युक्ते कमलं, राजीवम् इव लोचनं यस्याः सा राजीवलोचना इत्युक्ते यस्याः नेत्रं कमलम् इव सुन्दरमस्ति तादृशी काचित् कन्या जाता। तादृशीं कन्यां सा सुषुवे। तत्र सूते इति क्रियापदं, क्रिया इत्युक्ते लट्लकारे सूते इति भवति। सूते, सुवाते, सुवते इत्युक्ते जन्म दत्तवती इत्यर्थः। सूते, प्रसूते इत्येवं प्रयोगः। अत्र धातूनां दशगणाः ये भवन्ति तेषु दशसु गणेषु द्वितीयगणे एषः भवति। सूते, सुवाते, सुवते इत्यादि रूपाणि। अत्र सुषुवे इति लिट्लकारस्य रूपम्। लिट्लकारे सुषुवे, सुषुवाते, सुषुविरे इत्येवं रूपाणि भवन्ति। तत्र रूपचन्द्रिका इति पुस्तकम् अस्ति चेत् तत्र सर्वे भवन्तः द्रष्टुं शक्नुवन्ति। एवञ्च तादृशीं कन्यां, तादृश्यै कन्यै सा जन्म दत्तवती, तादृशीं कन्यां सा प्रसूतवती। क्रियाश्च तस्यां मुदितः चक्रे च नृपसत्तमः। तस्याः क्रियाः इत्युक्ते सर्वविधाः संस्काराः। जन्मनः आरभ्य याः ये संस्काराः करणीयाः ते एव सर्वाः क्रियाः। मुदितः नृपसत्तमः चक्रे। मुदितः इत्युक्ते सन्तुष्टः। पुत्री जाता इति महान्तं सन्तोषं प्राप्तवान् सः नृपसत्तमः। नृपसत्तमः इत्युक्ते नृपश्रेष्ठः, नृपेषु अत्यन्तं श्रेष्ठः नृपसत्तमः। सः तस्याः क्रियाः, तस्याः इत्युक्ते तस्याः इदानीं नवजातायाः कन्यायाः सर्वाः अपि क्रियाः सः चक्रे कृतवान् इत्यर्थः। चक्रे इति लिट्लकाररूपम्। तत्र करोति इति क्रियापदं, तत्र तस्य कुरुते इति आत्मनेपदिरूपं यद्भवति तस्य लिट्लकारे चक्रे इति रूपं भवति। चक्रे, चक्राते, चक्रिरे इत्येवं रूपाणि भवन्ति। तर्हि तस्याः संस्कारान् सः कृतवान्। अग्रे सावित्र्या प्रीतया दत्ता सावित्र्या हुतया ह्यपि सावित्रीत्येव नामास्याश्चक्रुर्विप्रास्तथा पिता। सावित्र्या प्रीतया दत्ता। इदानीम् एतस्याः कन्यायाः नाम सावित्री इत्येव कृतवान् सः। किमर्थम् इति चेत् प्रीतया सावित्र्या दत्ता। एतस्य व्रतेन सम्प्रीता सावित्री एतां कन्यां प्रदत्तवती इति कारणेन तदेकं कारणम्। सावित्र्या हुतया ह्यपि। सावित्री अत्र सावित्री इति शब्दस्य गायत्री इत्यर्थः स्वीकरणीयः। द्वितीयसावित्री शब्दस्य, प्रथमसावित्री शब्दस्य सावित्री देवी इति, द्वितीयसावित्री शब्दस्य गायत्री मन्त्रः इति। तन्नाम सावित्र्या सा हुता इत्युक्ते गायत्री मन्त्रेण तस्याः हवनं कृतं, तामुद्दिश्य हवनं कृतं। सा हुता इत्युक्ते तस्याः हवनं कृतम् इत्यर्थः। तेनापि कारणेन एतस्याः सावित्री इति नाम कृतवान्। एवञ्च सावित्रीत्येव नामास्याः, अस्याः नाम सावित्री इत्येव चक्रुः। अत्र चक्रुः इति परस्मैपदीरूपं लिट्लकारे। पूर्वं चक्रे इति आसीत् खलु। चक्रे इति लिट्लकारे
तत्र आत्मनेपदिरूपस्य लिट्लकारे एकवचनरूपम् चक्रे चक्राते चक्रिरे इत्यत्र चक्रे इति एकवचनम् अत्र इदानीं चक्रुः इति परस्मैपदिनः बहुवचनान्तं रूपम् चकार चक्रतुः चक्रुः इति रूपाणि कृतवन्तः इत्यर्थः के कृतवन्तः विप्राः विप्राः तथा पिता तत्र विद्यमानाः विप्राः इत्युक्ते ब्राह्मणाः इत्युक्ते वेदम् अधीतवन्तः विप्राः ते तथैव तस्याः पिता अश्वपतिः एते सर्वेपि तस्याः सावित्री इत्येव नाम चक्रुः सावित्री इत्येव नाम कृतवन्तः सावित्र्या प्रीतया दत्ता सावित्र्या हुतया ह्यपि सावित्री इत्येव नामास्याश्चक्रुर्विप्रास्तथा पिता सा विग्रहवतीव श्रीः व्यवर्धत नृपात्मजा कालेन चापि सा कन्या यौवनस्था बभूवः सा विग्रहवती श्रीः इव व्यवर्धत सा नृपात्मजा नृपायाः आत्मजा आत्मजा इत्युक्ते पुत्री नृपस्य आत्मजा इत्युक्ते नृपस्य पुत्री राज्ञः पुत्री सा विग्रहवती श्रीः इव व्यवर्धत विग्रहवती श्रीः इत्युक्ते लक्ष्मीः इत्युक्ते लक्ष्मीः शरीरं प्राप्य अत्र विग्रहः इति शब्दस्य शरीरम् इत्यर्थः शरीरम् इत्यस्मिन् अर्थे अनेके शब्दाः सन्ति देहः कायः तनुः शरीरं विग्रहः मूर्तिः गात्रम् इत्येवम् अनेके शब्दाः सन्ति पर्यायवाचिनः अनेके शब्दाः सन्ति तत्र विग्रहः इत्यपि अन्यतमः शब्दः एवञ्च विग्रहवती श्रीः इव इत्युक्ते लक्ष्मीः एव शरीरं प्राप्य आगच्छति चेत् कथं स्यात् तथा एषा दृश्यते स्म तथा सा व्यवर्धत विशेषेण सा वर्धितवती विशेषेण सा संवर्धिता कालेन चापि सा कन्या यौवनस्था बभूवः एवं गच्छता कालेन सा यौवनस्था अपि बभूव सा यौवनमपि प्राप्तवती युवतिः सा बभूव सा युवतिः अभवत् सा यौवनं प्राप्तवती तां सुमध्यां पृथुश्रोणीं प्रतिमां काञ्चनीमिव प्राप्तेयं देवकन्येति दृष्ट्वा सम्मेनिरे जनाः तां सुमध्याम् एतत्तु इदानीं कस्याश्चित् लक्षणवत्याः युवत्याः लक्षणम् अत्र उच्यते इत्युक्ते उत्तमलक्षणयुक्ता नारी कथम् इति अत्र सुमध्या इत्युक्ते मध्यभागः शोभमाना मध्यभागः शोभमानः भवति पृथुश्रोणी श्रोणी इत्युक्ते कट्याः अधोभागः जघनं सः भागः पृथुः इत्युक्ते स्थूलः एवञ्च सा पृथुश्रोणी आसीत् काञ्चनीं प्रतिमाम् इव इत्युक्ते सुवर्णस्य प्रतिमा इव सा आसीत् इत्युक्ते तथा शोभते स्म इति तथा प्रकाशते स्म काञ्चनी प्रतिमा काञ्चनम् इत्युक्ते सुवर्णं काञ्चनी इत्युक्ते सुवर्णेन निर्मितम् इत्यर्थः काञ्चनी इत्युक्ते सुवर्णेन निर्मिता इत्युक्ते तत्र स्त्रीलिङ्गे प्रयोगः करणीयः चेत् काञ्चनीका अत्र प्रतिमा इत्युक्ते सुवर्णस्य प्रतिमा यदि निर्मीयते तर्हि कथं स्यात् कथं तस्य प्रकाशः स्यात् कथं तस्याः प्रतिमायाः शोभा स्यात् तथा एतस्याः अपि आसीत् प्राप्तेयं देवकन्येति दृष्ट्वा सम्मेनिरे जनाः एषा देवकन्या प्राप्ता इति जनाः एतां दृष्ट्वा सम्मेनिरे इत्युक्ते सम्मानं कृतवन्तः इति तस्याः आदरं कृतवन्तः तस्याः प्रशंसां कृतवन्तः सम्मन्यते मन्यते इति प्रसिद्धं क्रियापदं तस्य लिट्लकारे मेने मेनाते मेनिरे इति रूपाणि भवन्ति तर्हि सम्मन्यते इति क्रियापदं स्वीकुर्मः चेत् सम्मेने सम्मेनाते सम्मेनिरे
इति रूपाणि भवन्ति। इत्युक्ते सम्मानं कृतवन्तः इत्यर्थः। तां दृष्ट्वा जनाः सर्वेपि जनाः तस्याः सम्मानं कृतवन्तः, तां सम्मेनिरे। एवं रीत्या तस्याः वृद्धिः जाता इति। अत्र कस्यापि सन्देहः अस्ति चेत् प्रष्टुं शक्नोति। Okay, so if anybody has any questions, you can raise your hand. Okay, we have Kannan. Yes, Kannan. एकं पदमस्ति आहुः। आमां तस्य अर्थं तत्र आहुः इति तत्र आह आहतुः आहुः इत्येवं रूपाणि भवन्ति। वस्तुतः एतानि रूपाणि लट्लकारस्य रूपाण्येव। वदति इत्यर्थः, आह इत्यस्य वदति इत्यर्थः, किन्तु एतत् आदेशरूपेण इत्युक्ते ब्रवीति इति यत् क्रियापदमस्ति तस्यैव तत्र क्रियापदस्यैव आदेशः भवति। इत्युक्ते तस्य स्थाने आह इति रूपं भवति। आह आहतुः आहुः इति। तस्य अन्यानि रूपाणि अहं न स्मरामि इदानीं, किन्तु वदति इत्येव अर्थः तस्य। ब्रवीति इति यत् क्रियापदमस्ति तस्यैव तस्य स्थाने आह आहतुः आहुः इति रूपाणि भवन्ति। We use the word ahvayati. किन्तु आह्वयति इति शब्दस्य एतस्य ब्रूञ् व्यक्तायां वाचि आह। सत्यं सत्यं ब्रवीति सत्यं सत्यं उवाच, इट् विल् बि उवाच। आमामाम्। तत्र आह्वयति इत्यत्र ह्वयते, पुनः तत्र आङ् इति उपसर्गः अपि योज्यते, अतः आह्वयति इति भवति तत्र। किन्तु अत्र तु उपसर्गः कोऽपि नास्ति। तत्र आ इत्यस्ति चेदपि सः उपसर्गः न, तत्र क्रियापदे विद्यमानः एव आकारः। एवञ्च तत्र आह इति तस्मिन् अर्थे। अन्यः कोऽपि सन्देहः अस्ति वा? Nisarga, you said Ajna. Nisarga generally nature, Prakriti. How is nisarga, contextual meaning is Ajna or? काण्टेक्स्चुवल् मीनिङ्ग् एव सत्यम्। अत्र अस्मिन् सन्दर्भे अस्माभिः आज्ञा इत्यर्थः स्वीकरणीयः तावदेव। इत्युक्ते तत्र कदाचित् अन्येषु अपि अर्थेषु प्रयोगः भवति। इत्युक्ते प्रसिद्धः अर्थः कश्चन भवति, किन्तु अन्येषु अपि अर्थेषु प्रयोगः दृश्यते। अत्र निसर्गः इति शब्दस्य तदेव मुख्यार्थः तु यथा वयं जानीमः, मुख्यार्थः निसर्गः इत्यस्य प्रकृतिः इति। किन्तु अत्र निसर्गः इति शब्दस्य आज्ञा इत्यर्थे प्रयोगः कृतः। We can continue, Mahodaya. No more questions. अग्रिमं पुटं उद्घाटयामि। तां तु पद्मपलाशाक्षीं ज्वलन्तीमिव तेजसा न कश्चिद्वरयामास तेजसा प्रतिवारितः। पश्यन्तु इदानीं तस्याः तेजः कीदृशम् आसीत् इत्युक्ते, सामान्यतः एतादृशसन्दर्भेषु तादृशी काचित् कन्या अस्ति चेत् सर्वेपि तां परिणेतुम् अहमहमिकया आगच्छन्ति, अग्रे आगच्छन्ति। किन्तु एतस्याः तेजः
अत्यन्तं प्रखरमासीत्। कथम् इति चेत् कोऽपि राजकुमारः अथवा यः कोऽपि राजकुमारो वा ऋषिकुमारो वा कोऽपि तां परिणेतुं सिद्धः नासीत्। तस्याः तेजसा एव सः प्रतिवारितः भवति स्म। प्रतिवारितः इत्युक्ते सः प्रतिप्रेषितः भवति स्म। इत्युक्ते तस्याः तेजसः पुरतः सः स्थातुं न शक्नोति स्म। अतः तस्याः तेजसा प्रतिवारितः न कश्चित् तां वरायामास। वरयति इत्युक्ते इच्छति इत्यर्थः। वरायामास इति वरयति इत्यस्य लिट्लकार्यरूपं। न कश्चित् वरायामास, कोऽपि तां परिणेतुम् अग्रे न आगतवान्। किमर्थं? तां पद्मपलाशाक्षीं ज्वलन्तीमिव तेजसा। सा पद्मपलाशाक्षी, तत्र पद्मपलाशः इव इत्युक्ते पद्मपत्रमिव तस्याः नेत्रमासीत्। ज्वलन्ती आसीत् इत्युक्ते ज्वलन्ती इत्युक्ते अतीव कान्तिमती, अत्यंत प्रकाशेन युक्ता, अत्यधिक प्रकाशमाना सा आसीत्। इति कारणेन तस्याः तेजसा एव सर्वेपि निवार्यन्ते स्म, प्रतिवार्यन्ते स्म। तस्याः पुरतः स्थातुं न शक्नुवन्ति स्म। इति कारणेन कोऽपि तां न इष्टवान्। एवञ्च तां तु पद्मपलाशाक्षीं ज्वलन्तीमिव तेजसा न कश्चिद्वरयामास तेजसा प्रतिवारितः। अथोपोष्य शिरस्नाता देवतामभिगम्य सा हुत्वाग्निं विधिवत् विप्रान् वाचयामास कुर्वणी। तत्र पर्व इत्युक्ते उत्सवः। यथा दीपावली नवरात्रम् इत्यादिकं भवति तथा तादृशे कस्मिंश्चित् पर्वणि विप्रान् वाचयामास। अग्निं हुत्वा इत्युक्ते विधिवत् अग्निं हुत्वा, विधिवत् होमं कृत्वा। अग्निं हुत्वा इत्युक्ते अग्नौ हवनं कृत्वा, अग्नौ होमम् अग्निमुखेन होमं कृत्वा विप्रान् वाचयामास। इत्युक्ते विप्रान् वाचयामास इत्युक्ते तत्र निजन्तप्रयोगः। विप्राः वाचनं कुर्वन्ति। एषा विप्रान् वाचयामास इत्युक्ते विप्राणां द्वारा आशीर्वादं प्राप्तवती, स्वस्तिवाचनं प्राप्तवती, विप्राणां द्वारा स्वस्तिवाचनं कारितवती इत्यर्थः। कथं तत्र के विधयः सन्ति तत्र इति वदन्ति। अथ उपोष्य, उपोष्य इत्युक्ते उपवासं कृत्वा, इत्युक्ते आहारसेवनम् अकृत्वा उपवासं कृत्वा। उपोष्य, उपोषति इति क्रियापदम्, न क्षम्यताम्, उपवसति इति क्रियापदम्। वसति इति यत् प्रसिद्धं क्रियापदमस्ति तदेव क्रियापदम्। उप इति तत्र उपसर्गः। तर्हि उपवासं कृत्वा इत्युक्ते उपोष्य। शिरस्नाता, शिरस्नानं कृत्वा देवताम् अभिगम्य, देवतानाम् अभिगमनम्, अभिगमनम् इत्युक्ते दर्शनार्थं, देवतानां दर्शनार्थं गमनम् इत्यर्थः। देवतानां दर्शनार्थं गत्वा अग्निं हुत्वा, अग्नौ विधिवत् होमं कृत्वा ब्राह्मणानां विप्राणां द्वारा स्वस्तिवाचनानि सा कारितवती। कदा? एकस्मिन् पर्वणि, कस्मिंश्चित् पर्वणि। ततः सुमनसः शेषाः प्रतिगृह्य महात्मनः पितुः समीपमगमत् देवी श्रीरिव रूपिणी। ततः शेषाः सुमनसः ततः शेषाः प्रतिगृह्य। शेषः इति शब्दस्य तत्र प्रसादः इत्यर्थः।
प्रतिगृह्य सुमनसः सुमनसः इत्युक्ते देवतानाम् इत्युक्ते किं सुमनसः शेषाः प्रतिगृह्य सुमनसः प्रसादं स्वीकृत्य अत्र सुमनसः इत्यस्य देवाः इत्यर्थः सुमनसः इति बहुवचने प्रयोगः इत्युक्ते सुमनाः इति तत्र एकवचने प्रयोगः भवति सुमनस् इति प्रातिपदिकं सुमनाः सुमनसौ सुमनसः सुमनसं सुमनसौ सुमनसः इत्येवं रूपाणि तत्र भवन्ति अतः सुमनसः इति तत्र बहुवचनरूपम् अस्ति किन्तु शेषाः सुमनसः प्रतिगृह्य इति अस्ति अत्र प्रसादं स्वीकृत्य इति तत्र व्याख्याने विवरणे तत्र उक्तमस्ति किन्तु तत्र प्रथमः कथम् इति द्रष्टव्यं कदाचित् आर्षप्रयोगोऽपि भवितुमर्हति भवतु नाम प्रतिगृह्य महात्मनः पितुः समीपम् अगमत् महात्मनः पितुः समीपम् अश्वपतेः समीपं सा अगमत् गतवती देवी श्रीरिव रूपिणी पुनः तत्र पूर्वं यद् विशेषणम् उक्तमासीत् तदेव विशेषणम् इदानीं वदति देवी श्रीः इव रूपिणी इत्युक्ते लक्ष्मीः एव रूपं प्राप्य आकृतिं प्राप्य आगच्छति चेत् यथा स्यात् तथा एषा दृश्यते स्म तादृशी एषा अत्र पितुः समीपं गतवती साभिवाद्य पितुः पादौ शेषा पूर्वं निवेद्य च अत्र शेषाः इति प्रायः शेषा इति अत्र स्त्रीलिङ्गशब्दः स्यात् अन्यथा शेषाः निवेद्य इत्येवं प्रयोगः न भवति शेषा इति शब्दस्य शेषा इति आकारान्तशब्दः भवितुमर्हति अतः द्वितीयाविभक्तौ बहुवचने शेषाः इत्युक्ते प्रसादान् इत्यर्थः एवञ्च प्रसाद तत्र आनीतं प्रसादं पितुः सा अभिवाद्य पितुः पादौ अभिवाद्य पितुः पादयोः अभिवादनं कृत्वा शेषाः पूर्वं निवेद्य आदौ तत्र प्रसादं पित्रे निवेद्य पित्रे दत्त्वा हरि ओं श्रूयते खलु श्रूयते वदतु अस्तु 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 तत्र कदाचित् मम दूरवाण्यां किमपि सञ्जातमिति अभासत मम एवञ्च पितुः पादौ अभिवाद्य पितुः पादयोः अभिवादनं कृत्वा यः प्रसादः आनीतः तं प्रसादम् आदौ पित्रे निवेद्य पित्रे समर्प्य कृताञ्जलिर्वरारोहा नृपतेः पार्श्वमास्थिता वरारोह इत्युक्ते तत्र आरोहः इति शब्दस्यापि जघनं नितम्बः इत्यर्थः अस्ति वरः इत्युक्ते श्रेष्ठः इत्यर्थः इत्युक्ते अत्रापि स्त्रीलक्षणम् उच्यते तत्र सर्वत्रापि रामायणे महाभारते सर्वत्रापि तत्र स्त्रीणां लक्षणत्वेन एतदुच्यते सर्वत्र वरारोह तत्र पूर्वं किमासीत् पृथुश्रोणी तनुमध्या वेदीमध्या इत्येतादृशाः शब्दाः तत्र प्रयुज्यन्ते आरोहः इत्यस्य नितम्बः इत्यर्थः वस्तुतः वरारोहः इत्युक्ते तत्र प्रशस्तः नितम्बः यस्याः सा इति सा कृताञ्जलिः अञ्जलिं कृत्वा अञ्जलिः इत्युक्ते तत्र द्वयोः हस्तयोः संयोजनेन तत्र द्वयोः करतलयोः प्रसारणेन अपि च तयोः द्वयोः संयोजनेन च या आकृतिः भवति सा एव अञ्जलिः इति एवञ्च अञ्जलिं कृत्वा साञ्जलिः भूत्वा पितुः नृपतेः पितुः पार्श्वम् आस्थिता इत्युक्ते पितुः पार्श्वं पितुः समीपे सा स्थितवती यौवनस्थां तु तां दृष्ट्वा स्वां सुतां देवरूपिणीम् अयाच्यमानां सवरैः नृपतिर्दुःखितोऽभवत्
यौवनस्थां तु तां दृष्ट्वा स्वां सुतां देवरूपिणी। इदानीं युवती सञ्जाता अस्ति, देवरूपिणी अस्ति, तादृशीं स्वां सुतां दृष्ट्वा पुनः अयाच्यमाना। अयाच्यमाना इत्युक्ते केनापि सा याच्यमाना नास्ति। अयाच्यमाना इति अत्र कर्मणि प्रयोगः, कर्मणि शानच् प्रत्ययः अत्र। इत्युक्ते केनापि अयाच्यमाना इत्युक्ते न कोऽपि एतां याचते, एषा केनापि न याच्यते। अतः केनापि न याच्यमाना एषा तादृशीं एतां वरैः नृप अयाच्यमानां सवरैः नृपतिर्दुःखितोऽभवत्। वरैः इत्युक्ते अत्र वराः इत्युक्ते तां परिणेतुं ये आगच्छन्ति ते। वधूः वरः इति एवं तत्र वरः इति शब्दः अस्ति खलु, सः शब्दः अत्र। तत्र पूर्वं वरः इति शब्दः आगतः, तत्तु तपः कृत्वा देवाः यं वरं यच्छन्ति सः वरः भिन्नः। अत्र वरः इत्युक्ते तां परिणेतुं ये आगच्छन्ति ते। एवञ्च कैः अपि वरैः सा न याच्यमाना इति कारणेन सः नृपतिः दुःखितः अभवत्। इत्युक्ते मम पुत्रीं कोऽपि वरः आगत्य न याचते। किन्तु तत्र विशेषः अस्ति, सामान्यतः याचनां न करोति इत्यस्य कारणं किं भवति, एतां कोऽपि न इच्छति। इत्युक्ते एतस्यां कश्चन दोषः अस्ति इति कारणेन अन्ये न इच्छन्ति इति सामान्यतः भवति। किन्तु इदानीम् अत्र स्थितिः भिन्ना अस्ति। एतस्याः तथा तेजः अस्ति, एतस्याः तथा सामर्थ्यमस्ति, एतस्याः तथा कान्तिः सौन्दर्यम् इत्यादिकमस्ति, यत् तस्याः पुरतः स्थातुमेव असमर्थाः अन्ये राजकुमाराः इत्यादयः इति कारणेन ते एतां न याचन्ते स्म, एतां परिणेतुं ते अग्रे नागच्छन्ति स्म। एतत् दृष्ट्वा राजा अश्वपतिः अतीव दुःखितः जातः। यौवनस्थां तु तां दृष्ट्वा स्वां सुतां देवरूपिणीम् अयाच्यमानां सवरैः नृपतिर्दुःखितोऽभवत् इति। अग्रे राजा किं वदति, ताम् उद्दिश्य किं वदति इति अग्रे भवति। तद्वयम् अग्रिमकक्ष्यायां पश्यामः। अत्र सन्देहाः अन्ये केऽपि सन्देहाः सन्ति चेत् पृच्छन्तु कृपया, नो चेत् अत्र समापयितुं शक्नुमः। Anybody have any questions? You can ask now. महोदय शेषः विषये शेषः इति श्रुतवन्तः, पितृशेषः यज्ञशेषः वा इति। शेषः इति किञ्चित् भिन्नम् अस्ति खलु, अत्र आकारान्त पदमस्ति। तत्र अहं पुनः वेरिफै करोमि। अहं यथा गतकक्षायाम् उक्तवान्, अत्र यत् अहं पूर्वम् एतत् पठित्वा इदानीं न पाठयन् अस्मि। अहमपि इदानीं प्रथमवारम् एतं श्लोकं पठन् अस्मि इदानीम्। अतः एतत् पठनं केवलं भवतां कृते प्रथमं न, मम कृतेपि एतत् प्रथममेव। प्रथमवारम् अहम् एतं श्लोकम् इदानीं पठन् अस्मि। अतः तादृशाः विशिष्टशब्दाः केऽपि आगताः चेत् अहं तत्र किञ्चित् वेरिफै कृत्वा अग्रिमकक्षायां वदिष्यामि। अत्र शेषाः इति शब्दस्य विषये अहं किञ्चित् दृष्ट्वा वदिष्यामि। अस्तु, धन्यवादः। धन्यवादः, नमस्कारः सर्वे, नमस्कारः। Jayashree. Yauvanastha, yauvana, youth is understood. Why yauvanastha? Purvamapi same word used. यौवनस्था इति शब्दस्य यौवनम् इत्युक्ते तत्र यूत् इत्यर्थः। वस्तुतः ताम् उद्दिश्य पदं प्रयोक्तव्यं चेत् युवतिः इति पदं प्रयोक्तव्यम्, इत्युक्ते यंग लेडी इत्यस्मिन् अर्थे। अतः अत्र इदानीं यौवनम् इति सा स्थितिः भवति, तस्यां स्थितौ विद्यमाना इत्यर्थः यौवनस्था इत्युक्ते यौवने तिष्ठति इति यौवनस्था। यौवने तिष्ठति इति गृहस्थः करेक्ट, थैंक यू एवमेव यौवनस्था। एवं यौवने तिष्ठति इति विग्रहवाक्यं भवति।
अन्यत् किमपि? Any other questions? Yeah, Shad Vimshati Sloka. That Samme Nire. What is, you said the meaning, but I also want to know the meaning once again, and Dhatu also there. तत्र मनधातुः, तत्र मन इति तत्र धातोः स्वरूपं मन इत्येव स्यात्। तत्र मन इत्यस्ति, मनु इत्यस्ति, तत्र बहवः धातवः सन्ति। एतत् एषः चतुर्थगणे भवति। मन्यते इति तत्र क्रियापदं लट्लकारे मन्यते इति। मन्यते इति अत्र कर्मणि प्रयोगः न, अपि तु कर्तरि एव। मन्यते, मन्येते, मन्यन्ते, अत्र प्रयोगः भवति खलु। सः अहं भवन्तं सज्जनं मन्ये। सः Which slokam is this? सः तं 26. मन्यते। 26th. Shadvimsh. एवं रीत्या अत्र मन्यते इति चिन्तयति इत्यर्थे मन्यते इति क्रियापदं। तत्र तस्य लिट्लकारे रूपाणि भवन्ति मेने, मेनाते, मेनिरे इत्येवं। लिट्लकारः तु भूतकाले भवति, मतवन्तः इति एवम्। अत्र पुनः सम् इति उपसर्गोऽपि योजितः अस्ति। तर्हि सम्मन्यते, तत्र मन्यते इत्यनेन सह सम् इति उपसर्गस्य योजनेन सम्मन्यते इति रूपं भवति। तर्हि सम्मन्यते, सम्मन्येते, सम्मन्यन्ते। किन्तु तत्र सम्मन्यते इत्यस्य अर्थः भवति आदरं करोति इति। केवलं मन्यते इत्यस्य अर्थः चिन्तयति इति, किन्तु सम्मन्यते इति क्रियापदस्य अर्थः भवति आदरं करोति इति। तर्हि तस्य रूपाणि सम्मन्यते, सम्मन्येते, सम्मन्यन्ते, पुनः तत्र लिट्लकारे सम्मेने, सम्मेनाते, सम्मेनिरे इत्येवं रूपाणि भवन्ति। आदरं कृतवन्तः इत्यर्थः। Okay, thanks. And I have one more question. I don't know whether it's the right way to ask it. That is the Saptadasha, 17th sloka. You can ask in any way, no problem. Yeah, there is no reference to Brahma there at all. So I didn't understand how. Where is that in the the verb? At least Brahma is referred to. I don't see the Brahma reference. At least I don't. Sorry. He's breaking up actually. I don't know about others. I'm not able to hear it. Clarities. Mahodaya, Ganamurthy Mahodaya. Your voice is breaking a little. Yeah. एवं वा? इदानीं कथमस्ति? इदानीम् उत्तमम् अस्ति। न, अहं वस्तुतः परिवर्तनं किमपि न कृतवान्, एवमेव स्वयं तत् जातम्। तत्र ब्रह्मा इति शब्दः न प्रयुक्तः, किन्तु तत्र पितामहः इति एकः शब्दः प्रयुक्तः, अपरः स्वयंभूः इति शब्दः प्रयुक्तः। द्वयोरपि अर्थः ब्रह्मा इत्येव। तत्र अमरकोशे पितामहः इति शब्दः, स्वयंभू इति शब्दः इति शब्दद्वयमपि ब्रह्मा इत्यस्मिन् अर्थे अमरकोशे उक्तमस्ति। तत्र ब्रह्मात्मको सुरज्येष्ठः परमेष्ठी पितामहः हिरण्यगर्भो लोकेशः स्वयंभूश्चतुराननः इत्येवम् अमरकोशे पदानि। अत्र पितामहः स्वयंभूः इति एवं शब्दद्वयमपि तत्र। Okay, understand. Yeah. Thank you. Yeah, got it. Okay, Mahodaya, I think everybody is done. अस्तु, तर्हि सम्यक् एव। शान्तिमन्त्रं वदामि। शान्तिमन्त्रेण सह समापयामि। I have a question, Vani. अवश्यम्। मम तु चिन्ता नास्ति, मम तु महान् समयः अस्ति अतः। The word Uttaram, you said in the Ashtadasha shloka. Uttaram meaning you gave is argument. Okay. Uttaram as Prashnottari. That Uttaram answer is one meaning. Na? सत्यं, तदेव वस्तुतः सः एव प्रसिद्धः अर्थः वस्तुतः। Okay. आन्सर् इत्येव प्रसिद्धः अर्थः। किन्तु अत्र अस्मिन् सन्दर्भे केवलम् उत्तरम् इत्युक्ते प्रत्युत्तरम् इत्युक्ते आर्ग्युमेण्ट् इति। केवलं
अस्मिन् सन्दर्भे सः अर्थः। Then the 24th this thing Ah. chakre chakruhu. The difference is only on the atmanepadi parasmepadi. Satyam, satyam. Arthe kopi bhedah nasti. The meaning is one and the same. Yes, yes, yes. There is no difference in the meaning. Okay. Thank you. Actually, Vani, time is available. Can we ask more? Or? You can ask. You can ask. No problem. Yeah. 22 and that Sushuve. Susuve. Can you please? I probably didn't catch that. Praptakale. तत्र सुषुवे इत्यत्र सुषुवे इति यत् क्रियापदमस्ति तत् तत्र द्वितीयगणे भवति। सूते सुवाते सुवते इति तस्य रूपाणि। तस्य अर्थः भवति तत्र जन्म दत्तवती। सूते इत्युक्ते जन्म ददाति जनयति इत्यर्थः। Okay. To give birth to a child इत्यर्थः सूते इति तत् क्रियापदरूपेण भवति। Okay. Like तस्य लिट्लकार रूपं भवति सुषुवे इति। सुषुवे सुषुवाते सुषुविरे इति। लट्लकारे रूपाणि भवन्ति सूते सुवाते सुवते इति, किन्तु लिट्लकारे सुषुवे सुषुवाते सुषुविरे इति। Okay. भवन्तः एतादृशानां क्रियापदानां रूपाणि तत्र द्रष्टुम् इच्छन्ति चेत् तत्र रूपचन्द्रिका इति पुस्तकमस्ति। तत्र केषाञ्चन रूपाणि लभ्यन्ते किन्तु सर्वेषां न लभ्यन्ते, किन्तु तत् पुस्तकमस्ति चेत् तस्य परिशीलनं कर्तुं शक्नुवन्ति। तथैव शृङ्गेरीतः धातुचन्द्रिका इति एकं पुस्तकं ततः प्रकाशितमस्ति। तत्र 1200 धातवः तत्र उक्ताः। 1200 धातूनां 10 लकारेषु रूपाणि तत्र दत्तानि सन्ति। तस्यापि परिशीलनं कर्तुं शक्यते। इत्युक्ते तत्र एतेषां रूपाणि अपि वयं प्राप्तुं शक्नुमः। प्रसिद्धानां क्रियापदानां रूपाणि तत्र सन्ति। Okay. Okay. So this Sushuve is also similar to the Prasutavati. Same, प्रसूते right? सत्यं। सूते प्रसूते इति समानमेव। प्रायः उपसर्गस्य योजनं कदाचित् क्रियते। सूते प्रसूते प्रसूते प्रसुवाते प्रसुवते। Yes. So Ram, yeah, Ram, you might be familiar with the Prasuta, that dhatu, right? Yeah. Yeah. So it is the same, just the form change. Vijaya, you had a question. तत्र तस्य विविधानि रूपाणि कदाचित् देश तत्र प्रान्तीयभाषास्वपि प्रसूतिः प्रसवः इत्यस्ति खलु। प्रसवः इति शब्दः प्रसिद्धः। प्रसवः इत्युक्ते एतस्यैव भावः प्रत्ययान्तं रूपं। डेलिवरी इत्यर्थः इति शब्दः भवति खलु आङ्ग्लभाषायां। तस्मिन् अर्थे प्रसवः इति। टु डेलिवर् अथवा टु गिव् बर्त् इत्यर्थे सूते इति तत्र लट्लकारे। Vijaya, you have a question? गतसप्ताहे भवान् कसु प्रत्ययस्य विषये उक्तवान् खलु उपजग्मिवान् इति। आम्। तस्य स्त्रीलिङ्गपदं तर्हि उपजग्मुषी भवति वा यथा विदुषी? सत्यं सत्यम् उपजग्मुषी इति भवति। अस्तु, धन्यवादः। Kannan, you have a question. Yeah, this the same thing what Ram asked. Prarthakade Pinda Pradhanam time you recite a mantra Asmat Kula Prasuda Mridebhyaha. It's the same Prasudi only. That is birth and death. Satyam. Okay. Satyam. Thank you. Any other questions, anybody? I have one final question, a general question. This Arsha Prayoga that you talked about. You talked about, at least what I understood from the way you talked Arsha Prayoga is some of the expressions are probably old. So that is the way you yes. correct? So, yes. So, okay.
Can you comment? I mean, is it very prevalent in this, or is it only one example that you called out? No, actually, in Mahabharata and Ramayana, there are so many. There are hundreds of such usages. They are called Arsha Prayoga. इत्युक्ते अत्र तु इतोपि वयं प्राप्नुमः. इदानीम् अत्र सत्यवान् सावित्री कथायामेव वयं बहून् एतादृशान् प्रयोगान् प्राप्तुं शक्नुमः. तत्र इदानीं रामायणं स्वीकुर्मः चेत् रामायणे 24,000 श्लोकाः सन्ति. तत्र प्रायः शताधिकानि इत्यपि न, प्रायः 1000 समीपं वयं तादृशान् आर्षप्रयोगान् प्राप्तुं शक्नुमः. इत्युक्ते वयम् अपशब्दः इति न वदामः. किमर्थम् इत्युक्ते पाणिनेः पूर्वं यत् संस्कृतमासीत् तस्मिन् संस्कृते एतत् सर्वं कृतम्. तेन कारणेन तत्र तस्मिन् काले यत् संस्कृतं प्रचलितमासीत् तस्य एतत् स्वरूपम्. अतः तत्र पाणिनेः ये नियमाः सन्ति तेषां नियमानां पालनं तत्र न दृश्यते. किन्तु इदानीं वयं यदा प्रयोगं कुर्मः अस्माभिः पाणिनेः नियमानुसारं यत् रूपं सिद्ध्यति तस्यैव रूपस्य प्रयोगः करणीयः. We have to use Paninian form. Grammar. Paninian grammar only. Paninian grammar. Okay. And one related question: this Vyakaranam structuring has been done by Panini. He's done only the structuring that was existing at that point of time, right? Yes. And Vyakaranam also, it's my understanding. I don't know whether I'm correct on that. There are two streams. One is related to the Vedic part, other one is to the literary part. Yes. Little different. And which one did Panini codify? Only the literary part or the earlier thing also? Because Vedas would have been both. No, most of the rules made by Panini were about the Laukika Sanskritam. Actually, we call it as Laukika Sanskritam. The Sanskritam which we use now is Laukika Sanskritam, and the Sanskritam which we find in Vedas is called Vaidika Sanskritam. Most of the Panini's rules are about Laukika Sanskritam only. किन्तु तत्र केचन तादृशाः नियमाः मध्ये मध्ये सन्ति ये वैदिकशब्दानां कृते अपि तेन उक्ताः. इत्युक्ते इदानीं वयं हस्तः हस्तौ हस्ताः इति वदामः. लौकिकसंस्कृते तथा भवति, किन्तु वैदिकसंस्कृते तथा न. वैदिकसंस्कृते हस्तः हस्तौ हस्तासः इति भवति. देवः देवौ देवासः इत्येवं. तथैव तत्र कर्णेन कर्णाभ्यां कर्णैः इति लौकिकसंस्कृते, किन्तु वैदिकसंस्कृते कर्णेन कर्णाभ्यां कर्णेभिः भद्रं कर्णेभिः शृणुयाम इत्येवम् अस्ति खलु. एवं रीत्या तत्र केचन भेदाः सन्ति. तत्र पाणिनिः वैदिकसंस्कृते यद् रूपं भवति तदपि वदति, किन्तु सम्पूर्णतया न वदति. तस्य मुख्यं लक्ष्यं तु लौकिकसंस्कृतमेव. इत्युक्ते इदानीम् अस्माभिः यत् प्रयोक्तव्यमस्ति लोके यत् संस्कृतं प्रसिद्धं तदेव. Puranas, which some Vyakaran does it follow? Vaidika Sanskritam? The Puranas, the Ramayana, Bhagavad Gita. No, in Puranas actually we see different types of languages. Different languages means tatra vastutah sarvamapि vyasena rachitam iti vayam vadaमः, किन्तु तत्र प्रक्षेपाः अपि सन्ति. इत्युक्ते अन्ये स्वीयान् श्लोकान् अपि योजितवन्तः. ते तु ये योजितवन्तः तेषां कालीना भाषा भवति. अतः सर्वत्र समाना भाषा न दृश्यते. किन्तु वयं महाभारतस्य विषये वक्तुं शक्नुमः. महाभारतस्य भाषा तु व्यासस्य काले या भाषा आसीत् सा एव. पुनः तत्र किं व्याकरणम् इत्यपि वक्तुं न शक्यते. यतोहि व्यासो वा वाल्मीकिरो वा तत्र व्याकरणं दृष्ट्वा कुर्वन्ति इति न. ते यत् लिखन्ति तदनुसारं तत्र व्याकरणनियमान् अन्ये कुर्वन्ति.
Any other questions? So Kannan, you got your answer, right? Yes. Okay. Astu Mahoday. अस्तु तर्हि शान्तिमन्त्रेण सह समापयामः। अहं शान्तिमन्त्रं वदामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। शुभरात्रिः सर्वेभ्यः। शुभरात्रिः। धन्यवादाः। धन्यवादः।